श्रीपुरुषोत्तममाहात्म्यं श्रीकृष्ण उवाच। शृणो राधे प्रवक्ष्यामि ज्ञानमाध्यात्मिकं परं। यच्छ्रुत्वा हालिको मूर्खः सद्यो भवति पंडितः। जात्याहं जगतां स्वामी किं रुक्मिण्यादियोषितां। कार्यकारणरूपोऽहं व्यक्तो राधे पृथक् पृथक्। एकात्माहं च विश्वेषां जात्या ज्योतिर्मयः स्वयं। सर्वप्राणिषु व्यक्ता चाप्या ब्रह्मादितृणादिषु। एकस्मिश्च भुक्तवती न तुष्टोऽन्यो जनस्तथा। मय्यात्मनि गतेऽप्येको मृतेऽप्यन्यः सुजीवति। जात्याहं कृष्णरूपश्च परिपूर्णतमः स्वयं। गोलोके गोकुले रम्ये क्षेत्रे वृन्दावने वने। द्विभुजो गोपवेशश्च स्वयं राधापतिः शिशुः। गोपालैर्गोपिकाभिश्च सहितः कामधेनुभिः। चतुर्भुजोऽपि वैकुण्ठे द्विधारूपः सनातनः। लक्ष्मी सरस्वती कान्तः सततं शान्तविग्रहः। यनमानसी सिन्धुकन्या मर्त्यलक्ष्मीपतिर्भुवि। श्वेतद्वीपे च क्षीरोदे तत्रापि च चतुर्भुजः। अहं नारायणर्षिश्च नरो धर्मः सनातनः। धर्मवक्ता च धर्मिष्ठो धर्मवर्त्मप्रवर्तकः। शान्तिर्लक्ष्मीस्वरूपा च धर्मिष्ठा च पतिव्रता। अत्र तस्याः पतिरहं पुण्यक्षेत्रे च भारते। सिद्धेशः सिद्धिदः साक्षात् कपिलोऽहं सतीपतिः। नानारूपधरोऽहं व्यक्तिभेदेन सुन्दरी। अहं चतुर्भुजः शश्वतद्वारवत्यां रुक्मिणीपतिः। अहं क्षीरोदशायी च सत्यभामा गृहे शुभे। अन्यासां मन्दिरेऽहं च कायव्यूहात् पृथक् पृथक्। अहं नारायणर्षिश्च फाल्गुनस्य सारथिः। स नरर्षिर्धर्मपुत्रो मदंशो बलवान् भुवि। तपसा राधितस्तेन सारथ्येऽहं च पुष्करे। यथा त्वं राधिका देवी गोलोके गोकुले तथा। वैकुण्ठे च महालक्ष्मीर्भवती च सरस्वती। भवती मर्त्यलक्ष्मीश्च शान्तिर्लक्ष्मीस्वरूपिणी। कपिलस्य प्रिया कान्ता भारते भारती तथा। त्वं सीता मिथिलायां च त्वच्छाया द्रौपदी सती। द्वारवत्यां महालक्ष्मी भवती रुक्मिणी सती। पञ्चानां पाण्डवानां च भवती कलया प्रिया। रावणेन हृता त्वं च रामस्य कामिनी। नानारूपा यथा त्वं च छायया कलया सती। नानारूपस्तथाहं च श्वांशेन कलया तथा। परिपूर्णतमोऽहं च परमात्मा परात्परः। इति ते कथितं सर्वमाध्यात्मिकमिदं सति। राधे सर्वापराधं मे क्षमस्व परमेश्वरी। श्रीकृष्णवचनं श्रुत्वा परितुष्ट च राधिका। परितुष्टश्च गोप्यश्च प्रणेमुः परमेश्वरम्। श्रीकृष्ण उवाच। शृणो राधे प्रवक्ष्यामि ज्ञानमाध्यात्मिकं परं। यच्छ्रुत्वा हालिको मूर्खः सद्यो भवति पंडितः। जात्याहं जगतां स्वामी किं रुक्मिण्यादियोषितां। कार्यकारणरूपोऽहं व्यक्तो राधे पृथक् पृथक्। एकात्माहं च विश्वेषां जात्या ज्योतिर्मयः स्वयं। सर्वप्राणिषु व्यक्ता चाप्या ब्रह्मादितृणादिषु। एकस्मिश्च भुक्तवती न तुष्टोऽन्यो जनस्तथा। मय्यात्मनि गतेऽप्येको मृतेऽप्यन्यः सुजीवति। जात्याहं कृष्णरूपश्च परिपूर्णतमः स्वयं। गोलोके गोकुले रम्ये क्षेत्रे वृन्दावने वने। द्विभुजो गोपवेशश्च स्वयं राधापतिः शिशुः।
गोपालैर्गोपिकाभिश्च सहितः कामधेनुभिः। चतुर्भुजोऽपि वैकुण्ठे द्विधा रूपः सनातनः। लक्ष्मी सरस्वती कान्तः सततं शान्तविग्रहः। यनमानसी सिन्धुकन्या मर्त्यलक्ष्मीपतिर्भुवि। श्वेतद्वीपे च क्षीरोदे तत्रापि च चतुर्भुजः। अहं नारायणर्षिश्च नरो धर्मः सनातनः। धर्मवक्ता च धर्मिष्ठो धर्मवर्त्मप्रवर्तकः। शान्तिर्लक्ष्मीस्वरूपा च धर्मिष्ठा च पतिव्रता। अत्र तस्याः पतिरहं पुण्यक्षेत्रे च भारते। सिद्धेशः सिद्धिदः साक्षात् कपिलोऽहं सतीपतिः। नानारूपधरोऽहं व्यक्तिभेदेन सुन्दरी। अहं चतुर्भुजः शश्वतद्वारवत्यां रुक्मिणीपतिः। अहं क्षीरोदशायी च सत्यभामा गृहे शुभे। अन्यासां मन्दिरेऽहं च कायव्यूहात् पृथक् पृथक्। अहं नारायणर्षिश्च फाल्गुनस्य सारथिः। स नरर्षिर्धर्मपुत्रो मदंशो बलवान् भुवि। तपसाराधितस्तेन सारथ्येऽहं च पुष्करे। यथा त्वं राधिका देवी गोलोके गोकुले तथा वैकुण्ठे च महालक्ष्मीर्भवती च सरस्वती। भवती मर्त्यलक्ष्मीश्च शान्तिर्लक्ष्मीस्वरूपिणी। कपिलस्य प्रिया कान्ता भारते भारती तथा। त्वं सीता मिथिलायां च त्वच्छाया द्रौपदी सती। द्वारवत्यां महालक्ष्मी भवती रुक्मिणी सती। पञ्चानां पाण्डवानां च भवती कलया प्रिया। रावणेन हृता त्वं च रामस्य कामिनी। नानारूपा यथा त्वं च छायया कलया सती। नानारूपस्तथाहं च श्वांशेन कलया तथा। परिपूर्णतमोऽहं च परमात्मा परात्परः। इति ते कथितं सर्वमाध्यात्मिकमिदं सति। राधे सर्वापराधं मे क्षमस्व परमेश्वरी। श्रीकृष्णवचनं श्रुत्वा परितुष्ट च राधिका। परितुष्टश्च गोप्यश्च प्रणेमुः परमेश्वर। श्रीकृष्ण उवाच शृणो राधे प्रवक्ष्यामि ज्ञानमाध्यात्मिकं परम्। यच्छ्रुत्वा हालिको मूर्खः सद्यो भवति पण्डितः। जात्याहं जगतां स्वामी किं रुक्मिण्यादियोषिताम्। कार्यकारणरूपोऽहं व्यक्तो राधे पृथक् पृथक्। एकात्माहं च विश्वेषां जात्या ज्योतिर्मयः स्वयं। सर्वप्राणिषु व्यक्ता चाप्या ब्रह्मादितृणादिषु। एकस्मिश्च भुक्तवती न तुष्टोऽन्यो जनस्तथा। मय्यात्मनि गतेऽप्येको मृतेऽप्यन्यः सुजीवति। जात्याहं कृष्णरूपश्च परिपूर्णतमः स्वयं। गोलोके गोकुले रम्ये क्षेत्रे वृन्दावने वने। द्विभुजो गोपवेशश्च स्वयं राधापतिः शिशुः। गोपालैर्गोपिकाभिश्च सहितः कामधेनुभिः। चतुर्भुजोऽपि वैकुण्ठे द्विधा रूपः सनातनः। लक्ष्मी सरस्वती कान्तः सततं शान्तविग्रहः। यनमानसी सिन्धुकन्या मर्त्यलक्ष्मीपतिर्भुवि। श्वेतद्वीपे च क्षीरोदे तत्रापि च चतुर्भुजः। अहं नारायणर्षिश्च नरो धर्मः सनातनः। धर्मवक्ता च धर्मिष्ठो धर्मवर्त्मप्रवर्तकः। शान्तिर्लक्ष्मीस्वरूपा च धर्मिष्ठा च पतिव्रता। अत्र तस्याः पतिरहं पुण्यक्षेत्रे च भारते। सिद्धेशः सिद्धिदः साक्षात् कपिलोऽहं सतीपतिः। नानारूपधरोऽहं व्यक्तिभेदेन सुन्दरी। अहं चतुर्भुजः शश्वतद्वारवत्यां रुक्मिणीपतिः। अहं क्षीरोदशायी च सत्यभामा गृहे शुभे।
अन्यासां मन्दिरेऽहं च कायव्यूहात् पृथक् पृथक् अहं नारायणर्षिश्च फाल्गुनस्य सारथिः स नरर्षिर्धर्मपुत्रो मदंशो बलवान् भुवि तपसाराधितस्तेन सारथ्येऽहं च पुष्करे यथा त्वं राधिका देवी गोलोके गोकुले तथा वैकुण्ठे च महालक्ष्मीर्भवती च सरस्वती भवती मर्त्यलक्ष्मीश्च शान्तिर्लक्ष्मीस्वरूपिणी कपिलस्य प्रिया कान्ता भारते भारती तथा त्वं सीता मिथिलायां च त्वच्छाया द्रौपदी सती द्वारवत्यां महालक्ष्मी भवती रुक्मिणी सती पञ्चानां पाण्डवानां च भवती कलया प्रिया रावणेन हृता त्वं च रामस्य कामिनी नानारूपा यथा त्वं च छायया कलया सती नानारूपस्तथाहं च श्वांशेन कलया तथा परिपूर्णतमोऽहं च परमात्मा परात्परः इति ते कथितं सर्वमाध्यात्मिकमिदं सति राधे सर्वापराधं मे क्षमस्व परमेश्वरी श्रीकृष्णवचनं श्रुत्वा परितुष्टा च राधिका परितुष्टश्च गोप्यश्च प्रणेमुः परमेश्वर श्रीकृष्ण उवाच शृणो राधे प्रवक्ष्यामि ज्ञानमाध्यात्मिकं परं यच्छ्रुत्वा हालिको मूर्खः सद्यो भवति पंडितः जात्याहं जगतां स्वामी किं रुक्मिण्यादियोषितां कार्यकारणरूपोऽहं व्यक्तो राधे पृथक् पृथक् एकात्माहं च विश्वेषां जात्या ज्योतिर्मयः स्वयं सर्वप्राणिषु व्यक्ता चाप्या ब्रह्मादितृणादिषु एकस्मिश्च भुक्तवती न तुष्टोऽन्यो जनस्तथा मय्यात्मनि गतेऽप्येको मृतेऽप्यन्यः सुजीवति जात्याहं कृष्णरूपश्च परिपूर्णतमः स्वयं गोलोके गोकुले रम्ये क्षेत्रे वृन्दावने वने द्विभुजो गोपवेशश्च स्वयं राधापतिः शिशुः गोपालैर्गोपिकाभिश्च सहितः कामधेनुभिः चतुर्भुजोऽपि वैकुण्ठे द्विधारूपः सनातनः लक्ष्मी सरस्वती कान्तः सततं शान्तविग्रहः यनमानसी सिन्धुकन्या मर्त्यलक्ष्मीपतिर्भुवि श्वेतद्वीपे च क्षीरोदे तत्रापि च चतुर्भुजः अहं नारायणर्षिश्च नरो धर्मः सनातनः धर्मवक्ता च धर्मिष्ठो धर्मवर्त्मप्रवर्तकः शान्तिर्लक्ष्मीस्वरूपा च धर्मिष्ठा च पतिव्रता अत्र तस्याः पतिरहं पुण्यक्षेत्रे च भारते सिद्धेशः सिद्धिदः साक्षात् कपिलोऽहं सतीपतिः नानारूपधरोऽहं व्यक्तिभेदेन सुन्दरी अहं चतुर्भुजः शश्वतद्वारवत्यां रुक्मिणीपतिः अहं क्षीरोदशायी च सत्यभामा गृहे शुभे अन्यासां मन्दिरेऽहं च कायव्यूहात् पृथक् पृथक् अहं नारायणर्षिश्च फाल्गुनस्य सारथिः स नरर्षिर्धर्मपुत्रो मदंशो बलवान् भुवि तपसाराधितस्तेन सारथ्येऽहं च पुष्करे यथा त्वं राधिका देवी गोलोके गोकुले तथा वैकुण्ठे च महालक्ष्मीर्भवती च सरस्वती भवती मर्त्यलक्ष्मीश्च शान्तिर्लक्ष्मीस्वरूपिणी कपिलस्य प्रिया कान्ता भारते भारती तथा त्वं सीता मिथिलायां च त्वच्छाया द्रौपदी सती द्वारवत्यां महालक्ष्मी भवती रुक्मिणी सती पञ्चानां पाण्डवानां च भवती कलया प्रिया रावणेन हृता त्वं च रामस्य कामिनी नानारूपा यथा त्वं च छायया कलया सती
नानारूपस्तथाहं च श्वांशेन कलया तथा परिपूर्णतमोऽहं च परमात्मा परात्परः इति ते कथितं सर्वमाध्यात्मिकमिदं सति राधे सर्वापराधं मे क्षमस्व परमेश्वरी। श्रीकृष्णवचनं श्रुत्वा परितुष्ट च राधिका परितुष्टश्च गोप्यश्च प्रणेमुः परमेश्वरम्। श्रीकृष्ण उवाच शृणो राधे प्रवक्ष्यामि ज्ञानमाध्यात्मिकं परम् यच्छ्रुत्वा हालिको मूर्खः सद्यो भवति पंडितः। जात्याहं जगतां स्वामी किं रुक्मिण्यादियोषिताम् कार्यकारणरूपोऽहं व्यक्तो राधे पृथक् पृथक् एकात्माहं च विश्वेषां जात्या ज्योतिर्मयः स्वयं सर्वप्राणिषु व्यक्ता चाप्या ब्रह्मादितृणादिषु एकस्मिश्च भुक्तवती न तुष्टोऽन्यो जनस्तथा मय्यात्मनि गतेऽप्येको मृतेऽप्यन्यः सुजीवति। जात्याहं कृष्णरूपश्च परिपूर्णतमः स्वयं गोलोके गोकुले रम्ये क्षेत्रे वृन्दावने वने द्विभुजो गोपवेशश्च स्वयं राधापतिः शिशुः गोपालैर्गोपिकाभिश्च सहितः कामधेनुभिः चतुर्भुजोऽपि वैकुण्ठे द्विधारूपः सनातनः लक्ष्मी सरस्वती कान्तः सततं शान्तविग्रहः यनमानसी सिन्धुकन्या मर्त्यलक्ष्मीपतिर्भुवि श्वेतद्वीपे च क्षीरोदे तत्रापि च चतुर्भुजः अहं नारायणर्षिश्च नरो धर्मः सनातनः धर्मवक्ता च धर्मिष्ठो धर्मवर्त्मप्रवर्तकः शान्तिर्लक्ष्मीस्वरूपा च धर्मिष्ठा च पतिव्रता अत्र तस्याः पतिरहं पुण्यक्षेत्रे च भारते सिद्धेशः सिद्धिदः साक्षात् कपिलोऽहं सतीपतिः नानारूपधरोऽहं व्यक्तिभेदेन सुन्दरी अहं चतुर्भुजः शश्वतद्वारवत्यां रुक्मिणीपतिः अहं क्षीरोदशायी च सत्यभामा गृहे शुभे अन्यासां मन्दिरेऽहं च कायव्यूहात् पृथक् पृथक् अहं नारायणर्षिश्च फाल्गुनस्य सारथिः स नरर्षिर्धर्मपुत्रो मदंशो बलवान् भुवि तपसा राधितस्तेन सारथ्येऽहं च पुष्करे यथा त्वं राधिका देवी गोलोके गोकुले तथा वैकुण्ठे च महालक्ष्मीर्भवती च सरस्वती भवती मर्त्यलक्ष्मीश्च शान्तिर्लक्ष्मीस्वरूपिणी कपिलस्य प्रिया कान्ता भारते भारती तथा त्वं सीता मिथिलायां च त्वच्छाया द्रौपदी सती द्वारवत्यां महालक्ष्मी भवती रुक्मिणी सती पञ्चानां पाण्डवानां च भवती कलया प्रिया रावणेन हृता त्वं च रामस्य कामिनी नानारूपा यथा त्वं च छायया कलया सती नानारूपस्तथाहं च श्वांशेन कलया तथा परिपूर्णतमोऽहं च परमात्मा परात्परः इति ते कथितं सर्वमाध्यात्मिकमिदं सति राधे सर्वापराधं मे क्षमस्व परमेश्वरी। श्रीकृष्णवचनं श्रुत्वा परितुष्ट च राधिका परितुष्टश्च गोप्यश्च प्रणेमुः परमेश्वरम्। श्रीकृष्ण उवाच शृणो राधे प्रवक्ष्यामि ज्ञानमाध्यात्मिकं परम् यच्छ्रुत्वा हालिको मूर्खः सद्यो भवति पंडितः। जात्याहं जगतां स्वामी किं रुक्मिण्यादियोषिताम् कार्यकारणरूपोऽहं व्यक्तो राधे पृथक् पृथक् एकात्माहं च विश्वेषां जात्या ज्योतिर्मयः स्वयं सर्वप्राणिषु व्यक्ता चाप्या ब्रह्मादितृणादिषु एकस्मिश्च
रश्मिश्च भुक्तवती न तुष्टोऽन्योजनस्तथा मय्यात्मनि गतेऽप्येको मृतेऽप्यन्यः सुजीवति जात्याहं कृष्णरूपश्च परिपूर्णतमः स्वयं गोलोके गोकुले रम्ये क्षेत्रे वृन्दावने वने द्विभुजो गोपवेशश्च स्वयं राधापतिः शिशुः गोपालैर्गोपिकाभिश्च सहितः कामधेनुभिः चतुर्भुजोऽपि वैकुण्ठे द्विधारूपः सनातनः लक्ष्मी सरस्वती कान्तः सततं शान्तविग्रहः यनमानसी सिन्धुकन्या मर्त्यलक्ष्मीपतिर्भुवि श्वेतद्वीपे च क्षीरोदे तत्रापि च चतुर्भुजः अहं नारायणर्षिश्च नरो धर्मः सनातनः धर्मवक्ता च धर्मिष्ठो धर्मवर्त्मप्रवर्तकः शान्तिर्लक्ष्मीस्वरूपा च धर्मिष्ठा च पतिव्रता अत्र तस्याः पतिरहं पुण्यक्षेत्रे च भारते सिद्धेशः सिद्धिदः साक्षात् कपिलोऽहं सतीपतिः नानारूपधरोऽहं व्यक्तिभेदेन सुन्दरी अहं चतुर्भुजः शश्वतद्वारवत्यां रुक्मिणीपतिः अहं क्षीरोदशायी च सत्यभामा गृहे शुभे अन्यासां मन्दिरेऽहं च कायव्यूहात् पृथक् पृथक् अहं नारायणर्षिश्च फाल्गुनस्य सारथिः स नरर्षिर्धर्मपुत्रो मदंशो बलवान् भुवि तपसा राधितस्तेन सारथ्येऽहं च पुष्करे यथा त्वं राधिका देवी गोलोके गोकुले तथा वैकुण्ठे च महालक्ष्मीर्भवती च सरस्वती भवती मर्त्यलक्ष्मीश्च शान्तिर्लक्ष्मीस्वरूपिणी कपिलस्य प्रिया कान्ता भारते भारती तथा त्वं सीता मिथिलायां च त्वच्छाया द्रौपदी सती द्वारवत्यां महालक्ष्मी भवती रुक्मिणी सती पञ्चानां पाण्डवानां च भवती कलया प्रिया रावणेन हृता त्वं च रामस्य कामिनी नानारूपा यथा त्वं च छायया कलया सती नानारूपस्तथाहं च श्वांशेन कलया तथा परिपूर्णतमोऽहं च परमात्मा परात्परः इति ते कथितं सर्वमाध्यात्मिकमिदं सति राधे सर्वापराधं मे क्षमस्व परमेश्वरी श्रीकृष्णवचनं श्रुत्वा परितुष्ट च राधिका परितुष्टश्च गोप्यश्च प्रणेमुः परमेश्वर श्रीकृष्ण उवाच शृणो राधे प्रवक्ष्यामि ज्ञानमाध्यात्मिकं परं यच्छ्रुत्वा हालिको मूर्खः सद्यो भवति पंडितः जात्याहं जगतां स्वामी किं रुक्मिण्यादियोषितां कार्यकारणरूपोऽहं व्यक्तो राधे पृथक् पृथक् एकात्माहं च विश्वेषां जात्या ज्योतिर्मयः स्वयं सर्वप्राणिषु व्यक्ता चाप्या ब्रह्मादितृणादिषु एकस्मिश्च भुक्तवती न तुष्टोऽन्योजनस्तथा मय्यात्मनि गतेऽप्येको मृतेऽप्यन्यः सुजीवति जात्याहं कृष्णरूपश्च परिपूर्णतमः स्वयं गोलोके गोकुले रम्ये क्षेत्रे वृन्दावने वने द्विभुजो गोपवेशश्च स्वयं राधापतिः शिशुः गोपालैर्गोपिकाभिश्च सहितः कामधेनुभिः चतुर्भुजोऽपि वैकुण्ठे द्विधारूपः सनातनः लक्ष्मी सरस्वती कान्तः सततं शान्तविग्रहः यनमानसी सिन्धुकन्या मर्त्यलक्ष्मीपतिर्भुवि श्वेतद्वीपे च क्षीरोदे तत्रापि च चतुर्भुजः अहं नारायणर्षिश्च नरो धर्मः सनातनः धर्मवक्ता च धर्मिष्ठो धर्मवर्त्मप्रवर्तकः शान्तिर्लक्ष्मीस्वरूपा च
धर्मिष्ठा च पतिव्रता अत्र तस्याः पतिरहं पुण्यक्षेत्रे च भारते सिद्धेशः सिद्धिदः साक्षात् कपिलोऽहं सतीपतिः नानारूपधरोऽहं व्यक्तिभेदेन सुन्दरी अहं चतुर्भुजः शश्वतद्वारवत्यां रुक्मिणीपतिः अहं क्षीरोदशायी च सत्यभामा गृहे शुभे अन्यासां मन्दिरेऽहं च कायव्यूहात् पृथक् पृथक् अहं नारायणर्षिश्च फाल्गुनस्य सारथिः स नरर्षिर्धर्मपुत्रो मदंशो बलवान् भुवि तपसा राधितस्तेन सारथ्येऽहं च पुष्करे यथा त्वं राधिका देवी गोलोके गोकुले तथा वैकुण्ठे च महालक्ष्मीर्भवती च सरस्वती भवती मर्त्यलक्ष्मीश्च शान्तिर्लक्ष्मीस्वरूपिणी कपिलस्य प्रिया कान्ता भारते भारती तथा त्वं सीता मिथिलायां च त्वच्छाया द्रौपदी सती द्वारवत्यां महालक्ष्मी भवती रुक्मिणी सती पञ्चानां पाण्डवानां च भवती कलया प्रिया रावणेन हृता त्वं च रामस्य कामिनी नानारूपा यथा त्वं च छायया कलया सती नानारूपस्तथाहं च श्वांशेन कलया तथा परिपूर्णतमोऽहं च परमात्मा परात्परः इति ते कथितं सर्वमाध्यात्मिकमिदं सति राधे सर्वापराधं मे क्षमस्व परमेश्वरी श्रीकृष्णवचनं श्रुत्वा परितुष्ट च राधिका परितुष्टश्च गोप्यश्च प्रणेमुः परमेश्वर श्रीकृष्ण उवाच शृणो राधे प्रवक्ष्यामि ज्ञानमाध्यात्मिकं परं यच्छ्रुत्वा हालिको मूर्खः सद्यो भवति पंडितः जात्याहं जगतां स्वामी किं रुक्मिण्यादियोषितां कार्यकारणरूपोऽहं व्यक्तो राधे पृथक् पृथक् एकात्माहं च विश्वेषां जात्या ज्योतिर्मयः स्वयं सर्वप्राणिषु व्यक्ता चाप्या ब्रह्मादितृणादिषु एकस्मिश्च भुक्तवती न तुष्टोऽन्यो जनस्तथा मय्यात्मनि गतेऽप्येको मृतेऽप्यन्यः सुजीवति जात्याहं कृष्णरूपश्च परिपूर्णतमः स्वयं गोलोके गोकुले रम्ये क्षेत्रे वृन्दावने वने द्विभुजो गोपवेशश्च स्वयं राधापतिः शिशुः गोपालैर्गोपिकाभिश्च सहितः कामधेनुभिः चतुर्भुजोऽपि वैकुण्ठे द्विधारूपः सनातनः लक्ष्मी सरस्वती कान्तः सततं शान्तविग्रहः यनमानसी सिन्धुकन्या मर्त्यलक्ष्मीपतिर्भुवि श्वेतद्वीपे च क्षीरोदे तत्रापि च चतुर्भुजः अहं नारायणर्षिश्च नरो धर्मः सनातनः धर्मवक्ता च धर्मिष्ठो धर्मवर्त्मप्रवर्तकः शान्तिर्लक्ष्मीस्वरूपा च धर्मिष्ठा च पतिव्रता अत्र तस्याः पतिरहं पुण्यक्षेत्रे च भारते सिद्धेशः सिद्धिदः साक्षात् कपिलोऽहं सतीपतिः नानारूपधरोऽहं व्यक्तिभेदेन सुन्दरी अहं चतुर्भुजः शश्वतद्वारवत्यां रुक्मिणीपतिः अहं क्षीरोदशायी च सत्यभामा गृहे शुभे अन्यासां मन्दिरेऽहं च कायव्यूहात् पृथक् पृथक् अहं नारायणर्षिश्च फाल्गुनस्य सारथिः स नरर्षिर्धर्मपुत्रो मदंशो बलवान् भुवि तपसा राधितस्तेन सारथ्येऽहं च पुष्करे यथा त्वं राधिका देवी गोलोके गोकुले तथा वैकुण्ठे च महालक्ष्मीर्भवती च सरस्वती भवती मर्त्यलक्ष्मीश्च शान्तिर्लक्ष्मीस्वरूपिणी
कपिलस्य प्रिया कान्ता भारते भारती तथा त्वं सीता मिथिलायां च त्वच्छाया द्रौपदी सती द्वारवत्यां महालक्ष्मी भवति रुक्मिणी सती पञ्चानां पाण्डवानां च भवति कलया प्रिया रावणेन हृता त्वं च रामस्य कामिनी नानारूपा यथा त्वं च छायया कलया सती नानारूपस्तथाहं च श्वांशेन कलया तथा परिपूर्णतमोऽहं च परमात्मा परात्परः इति ते कथितं सर्वमाध्यात्मिकमिदं सति राधे सर्वापराधं मे क्षमस्व परमेश्वरी श्रीकृष्णवचनं श्रुत्वा परितुष्टा च राधिका परितुष्टश्च गोप्यश्च प्रणेमुः परमेश्वरम् श्रीकृष्ण उवाच शृणो राधे प्रवक्ष्यामि ज्ञानमाध्यात्मिकं परम् यच्छ्रुत्वा हालिको मूर्खः सद्यो भवति पंडितः जात्याहं जगतां स्वामी किं रुक्मिण्यादियोषिताम् कार्यकारणरूपोऽहं व्यक्तो राधे पृथक् पृथक् एकात्माहं च विश्वेषां जात्या ज्योतिर्मयः स्वयं सर्वप्राणिषु व्यक्ता चाप्या ब्रह्मादितृणादिषु एकस्मिश्च भुक्तवती न तुष्टोऽन्यो जनस्तथा मय्यात्मनि गतेऽप्येको मृतेऽप्यन्यः सुजीवति जात्याहं कृष्णरूपश्च परिपूर्णतमः स्वयं गोलोके गोकुले रम्ये क्षेत्रे वृन्दावने वने द्विभुजो गोपवेशश्च स्वयं राधापतिः शिशुः गोपालैर्गोपिकाभिश्च सहितः कामधेनुभिः चतुर्भुजोऽपि वैकुण्ठे द्विधारूपः सनातनः लक्ष्मी सरस्वती कान्तः सततं शान्तविग्रहः यनमानसी सिन्धुकन्या मर्त्यलक्ष्मीपतिर्भुवि श्वेतद्वीपे च क्षीरोदे तत्रापि च चतुर्भुजः अहं नारायणर्षिश्च नरो धर्मः सनातनः धर्मवक्ता च धर्मिष्ठो धर्मवर्त्मप्रवर्तकः शान्तिर्लक्ष्मीस्वरूपा च धर्मिष्ठा च पतिव्रता अत्र तस्याः पतिरहं पुण्यक्षेत्रे च भारते सिद्धेशः सिद्धिदः साक्षात् कपिलोऽहं सतीपतिः नानारूपधरोऽहं व्यक्तिभेदेन सुन्दरी अहं चतुर्भुजः शश्वतद्वारवत्यां रुक्मिणीपतिः अहं क्षीरोदशायी च सत्यभामा गृहे शुभे अन्यासां मन्दिरेऽहं च कायव्यूहात् पृथक् पृथक् अहं नारायणर्षिश्च फाल्गुनस्य सारथिः स नरर्षिर्धर्मपुत्रो मदंशो बलवान् भुवि तपसा राधितस्तेन सारथ्येऽहं च पुष्करे यथा त्वं राधिका देवी गोलोके गोकुले तथा वैकुण्ठे च महालक्ष्मीर्भवती च सरस्वती भवती मर्त्यलक्ष्मीश्च शान्तिर्लक्ष्मीस्वरूपिणी कपिलस्य प्रिया कान्ता भारते भारती तथा त्वं सीता मिथिलायां च त्वच्छाया द्रौपदी सती द्वारवत्यां महालक्ष्मी भवति रुक्मिणी सती पञ्चानां पाण्डवानां च भवति कलया प्रिया रावणेन हृता त्वं च रामस्य कामिनी नानारूपा यथा त्वं च छायया कलया सती नानारूपस्तथाहं च श्वांशेन कलया तथा परिपूर्णतमोऽहं च परमात्मा परात्परः इति ते कथितं सर्वमाध्यात्मिकमिदं सति राधे सर्वापराधं मे क्षमस्व परमेश्वरी श्रीकृष्णवचनं श्रुत्वा परितुष्टा च राधिका परितुष्टश्च गोप्यश्च प्रणेमुः परमेश्वरम् श्रीकृष्ण उवाच शृणो राधे प्रवक्ष्यामि ज्ञानमाध्यात्मिकं परम्
यच्छ्रुत्वा हालिको मूर्खः सद्यो भवति पंडितः। जात्याहं जगतां स्वामी किं रुक्मिण्यादियोषितां। कार्यकारणरूपोऽहं व्यक्तो राधे पृथक् पृथक्। एकात्माहं च विश्वेषां जात्या ज्योतिर्मयः स्वयं। सर्वप्राणिषु व्यक्ता चाप्या ब्रह्मादितृणादिषु। एकस्मिश्च भुक्तवती न तुष्टोऽन्यो जनस्तथा। मय्यात्मनि गतेऽप्येको मृतेऽप्यन्यः सुजीवति। जात्याहं कृष्णरूपश्च परिपूर्णतमः स्वयं। गोलोके गोकुले रम्ये क्षेत्रे वृन्दावने वने। द्विभुजो गोपवेशश्च स्वयं राधापतिः शिशुः। गोपालैर्गोपिकाभिश्च सहितः कामधेनुभिः। चतुर्भुजोऽपि वैकुण्ठे द्विधारूपः सनातनः। लक्ष्मी सरस्वती कान्तः सततं शान्तविग्रहः। यनमानसी सिन्धुकन्या मर्त्यलक्ष्मीपतिर्भुवि। श्वेतद्वीपे च क्षीरोदे तत्रापि च चतुर्भुजः। अहं नारायणर्षिश्च नरो धर्मः सनातनः। धर्मवक्ता च धर्मिष्ठो धर्मवर्त्मप्रवर्तकः। शान्तिर्लक्ष्मीस्वरूपा च धर्मिष्ठा च पतिव्रता। अत्र तस्याः पतिरहं पुण्यक्षेत्रे च भारते। सिद्धेशः सिद्धिदः साक्षात् कपिलोऽहं सतीपतिः। नानारूपधरोऽहं व्यक्तिभेदेन सुन्दरी। अहं चतुर्भुजः शश्वतद्वारवत्यां रुक्मिणीपतिः। अहं क्षीरोदशायी च सत्यभामा गृहे शुभे। अन्यासां मन्दिरेऽहं च कायव्यूहात् पृथक् पृथक्। अहं नारायणर्षिश्च फाल्गुनस्य सारथिः। स नरर्षिर्धर्मपुत्रो मदंशो बलवान् भुवि। तपसा राधितस्तेन सारथ्येऽहं च पुष्करे। यथा त्वं राधिका देवी गोलोके गोकुले तथा। वैकुण्ठे च महालक्ष्मीर्भवती च सरस्वती। भवती मर्त्यलक्ष्मीश्च शान्तिर्लक्ष्मीस्वरूपिणी। कपिलस्य प्रिया कान्ता भारते भारती तथा। त्वं सीता मिथिलायां च त्वच्छाया द्रौपदी सती। द्वारवत्यां महालक्ष्मी भवती रुक्मिणी सती। पञ्चानां पाण्डवानां च भवती कलया प्रिया। रावणेन हृता त्वं च रामस्य कामिनी। नानारूपा यथा त्वं च छायया कलया सती। नानारूपस्तथाहं च श्वांशेन कलया तथा। परिपूर्णतमोऽहं च परमात्मा परात्परः। इति ते कथितं सर्वमाध्यात्मिकमिदं सति। राधे सर्वापराधं मे क्षमस्व परमेश्वरी। श्रीकृष्णवचनं श्रुत्वा परितुष्ट च राधिका। परितुष्टश्च गोप्यश्च प्रणेमुः परमेश्वरम्। श्रीकृष्ण उवाच शृणो राधे प्रवक्ष्यामि ज्ञानमाध्यात्मिकं परम्। यच्छ्रुत्वा हालिको मूर्खः सद्यो भवति पंडितः। जात्याहं जगतां स्वामी किं रुक्मिण्यादियोषितां। कार्यकारणरूपोऽहं व्यक्तो राधे पृथक् पृथक्। एकात्माहं च विश्वेषां जात्या ज्योतिर्मयः स्वयं। सर्वप्राणिषु व्यक्ता चाप्या ब्रह्मादितृणादिषु। एकस्मिश्च भुक्तवती न तुष्टोऽन्यो जनस्तथा। मय्यात्मनि गतेऽप्येको मृतेऽप्यन्यः सुजीवति। जात्याहं कृष्णरूपश्च परिपूर्णतमः स्वयं। गोलोके गोकुले रम्ये क्षेत्रे वृन्दावने वने। द्विभुजो गोपवेशश्च स्वयं राधापतिः शिशुः। गोपालैर्गोपिकाभिश्च सहितः कामधेनुभिः। चतुर्भुजोऽपि वैकुण्ठे द्विधारूपः सनातनः।
लक्ष्मी सरस्वती कान्तः सततं शान्तविग्रहः यनमानसी सिन्धुकन्या मर्त्यलक्ष्मीपतिर्भुवि श्वेतद्वीपे च क्षीरोदे तत्रापि च चतुर्भुजः अहं नारायणर्षिश्च नरो धर्मः सनातनः धर्मवक्ता च धर्मिष्ठो धर्मवर्त्मप्रवर्तकः शान्तिर्लक्ष्मीस्वरूपा च धर्मिष्ठा च पतिव्रता अत्र तस्याः पतिरहं पुण्यक्षेत्रे च भारते सिद्धेशः सिद्धिदः साक्षात् कपिलोऽहं सतीपतिः नानारूपधरोऽहं व्यक्तिभेदेन सुन्दरी अहं चतुर्भुजः शश्वतद्वारवत्यां रुक्मिणीपतिः अहं क्षीरोदशायी च सत्यभामा गृहे शुभे अन्यासां मन्दिरेऽहं च कायव्यूहात् पृथक् पृथक् अहं नारायणर्षिश्च फाल्गुनस्य सारथिः स नरर्षिर्धर्मपुत्रो मदंशो बलवान् भुवि तपसा राधितस्तेन सारथ्येऽहं च पुष्करे यथा त्वं राधिका देवी गोलोके गोकुले तथा वैकुण्ठे च महालक्ष्मीर्भवती च सरस्वती भवती मर्त्यलक्ष्मीश्च शान्तिर्लक्ष्मीस्वरूपिणी कपिलस्य प्रिया कान्ता भारते भारती तथा त्वं सीता मिथिलायां च त्वच्छाया द्रौपदी सती द्वारवत्यां महालक्ष्मी भवती रुक्मिणी सती पञ्चानां पाण्डवानां च भवती कलया प्रिया रावणेन हृता त्वं च रामस्य कामिनी नानारूपा यथा त्वं च छायया कलया सती नानारूपस्तथाहं च श्वांशेन कलया तथा परिपूर्णतमोऽहं च परमात्मा परात्परः इति ते कथितं सर्वमाध्यात्मिकमिदं सति राधे सर्वापराधं मे क्षमस्व परमेश्वरी श्रीकृष्णवचनं श्रुत्वा परितुष्ट च राधिका परितुष्टश्च गोप्यश्च प्रणेमुः परमेश्वरम्